प्रतिपादितम्। अन्यत्र तु तन्त्रालोकादौ षडङ्गयोग एव भवति, किन्तु अत्र अष्टाङ्गयोगस्य निरूपणं वर्तते। उक्तं पूर्वं स्वेच्छया प्रकल्पितम्। अष्टाङ्गयोगे प्राणायामः, प्रत्याहारो, धारणा, ध्यानवीक्षणे जपः समाधिरित्यङ्गानि अंगी योगोष्टमः स्वयम्। अष्टमः अंगी योगः स्वयं योगः और अवशिष्ट सप्तांगानि एषु भूतपूर्विकया एव अष्टमे योगे प्रवेशः भवति। एवम् आहत्य योगस्य अष्टौ अंगानि सन्ति। तो धारणा ध्यान प्राणायाम प्रत्याहार धारणा ध्यान इत्यादिकं निरूप्य तदनन्तरं ध्यानम् अत्र किञ्चित् विशिष्टतया परिभाष्यते। चिन्ता तद्विषया ध्यानं तच्चादिष्टं मुहुर्मुहुः। चिंता नाम तद विषयाध्ययन ध्यायी चिंतायाम इत्यपि अने धातूनाम अनेकार्थत्वात् और धातोः तत्र धातूनाम अनेकार्थत्वात् इत्यनेन ध्यायी धातुः चिंतार्थम अपि क्वचित् प्रयुज्यते। तो चिंता तद विषयाध्यानं तच्चादिष्टं मुहुर्मुहुः। तो पौनः पुण्येन तत्र चित्तस्य कस्मिंश्चित् विषये आधानं भवति ध्यानं। तद्यथा गीतासु भगवता प्रोक्तं मय्येव मन आधत्स्व मयि बुद्धिं निवेशय। तो बुद्धेः निवेशनं मनसः आधानम् एव अत्र तत्र बारंबारं मुहुर्मुहुः इति ध्यानं पदेन निर्दिष्टं। तच्चादिष्टं मुहुर्मुहुः। तो धारणा निरुद्धस्य चित्तस्य त्रिनेत्र पंचवक्त्रादि आकार विषया या चिंता तद्ध्यानम्। पातंजले यथाभिमत ध्यानाद् वा। तो तत्र यथाभिमतं किम् अस्य अर्थः तत्तत् संप्रदायानुरोधेन जनैः पृथक्तया भिन्न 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 भिन्नतया क्रियते। किन्तु अत्र तु उक्तं स्पष्टमेव उक्तं ध्यानं भवति त्रिनेत्र पंचवक्त्रादि आकार विषया या चिंता। तो त्रिनेत्र पंच विषयादि आकार विषया अत्र उते ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं परुषमृगवराभीतिहस्तं प्रसन्नं पदमासीनं समं तात स्तुतममरगणैर् व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पंचवक्त्रं त्रिनेत्रम्। अत्र केवलं पंचवक्त्र त्रिनेत्र इत्यस्यैव उल्लेखः वर्तते। आदि इति पदेन तत्र यस्य यः उपास्य देवता तस्य मूर्तरूपे अपि ध्यानं शक्यते। यथा विष्णोः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम् इत्यादिवत् ब्रह्मणः वा गायत्र्या वा तत्र मुक्ता विद्रुम हेमनील धवलच्छाये मुखैः श्रीक्षणैः इत्यादिवत् ओ हेमाली हिमरक्ताभो वक्त्राम्बुज चतुष्टयम् इत्याद्याहुः अवसरान्तरेषु मुहुर्मुहुः उक्तं। तत्र पुनः पुनः तत्र ध्यानस्य चित्तस्य समाधानं भवति ध्यानं। तस्यैव एकतानतामेति ध्यानात् भवति। क्वचित् ध्यानात् ध्यानं भवति ततः पुनः व्युत्थानं भवति पुनः तत्र चित्तस्य आधातव्यं पुनः ततः व्युत्थानं भवति एवं ध्यानं भवति। प्रत्ययैकतानता ध्यानं। तो तत्र प्रत्ययैकतानता ध्यानं यदानीम् एकतानता भवति तदानीं तदेकतानतामेति स समाधिर्विधीयते। यदानीं ध्यान अनवच्छिन्न तैलधारावत् ध्याने सातत्यं भवति तदैव ध्यानं समाधि इति पदेन अविधीयते। तदेकतानतामेति समाधिर्विधीयते स समाधिर्विधीयते। तद्ध्यानम् एकतानतां ध्यायैकनिर्भासत्वं यदा अभ्येति। तत्र ध्येयाकारतया यदानीं ध्याता भवति अर्थात तत्र ध्यातुः स्वरूपशून्यम् एव समाधि अर्थनिर्भासमात्रम् इति पातंजल योगसूत्रे प्रोक्तम्। किन्तु ध्याता यदानीं नावशिष्यते केवलं ध्येयमात्रं यदानीम् अवशिष्यते तदानीं तस्यैव नाम समाधिः शास्त्रेषु प्रदर्श्यते। शास्त्रम् इति अत्र योगशास्त्रं पातंजलशास्त्रं तदैव अर्थमात्र निर्भासं स्वरूपशून्यम् इव समाधिः। स्वरूपशून्यं भवति ध्यातुः स्वरूपशून्यम्।
जपस्य लक्षणं तो अत्र अतिरिक्तं समाधि इत्यनेन सम्प्रज्ञात असम्प्रज्ञात इति समाधेर अनन्तरं यत् कैवल्यं भवति तेन कैवल्येन एव केवलेन मोक्षः न भवति इति आगमिकानां सिद्धान्तः। मोक्षस्तु भवति शक्तिपातोपदेशे शक्तिपातानन्तरं दीक्षया पाशानां क्षपणात् भवति मोक्षः। तदस्माभिः अध्ययनावसरे अधिगतम्। तो जपस्य लक्षणं किं? जपस्तदभाषणं ध्येयसम्मुखीकरणं मुने ऊहमिदानीं लक्षयितुम् तत्र जपः ऊह अर्थात् चिन्तनं। तो अत्र ऊहचिन्तनम् इति साधारणचित्तव्यापारः चिन्तनं नास्ति, किन्तु बुद्ध्यातीतविषयस्य जपस्तदभाषणं ध्येयं सम्मुखीकरणं ध्येयस्य सम्मुखीकरणं भवति जपः। ध्येयस्य जो सम्मुखीकरणं किं? पतञ्जलेषु अपि उच्यते स्वाध्यायात् इष्टदेवता संप्रयोगः, इष्टदेवता संप्रयोगः स्व अभिमुखीकरणं भवति जपः। जपस्तदभाषणं ध्येयसम्मुखीकरणं मुने ऊहमिदानीं लक्षयितुं मानसस्य अन्तः सञ्जल्परूपस्य रूपस्य उपांशुसंज्ञस्य च स्वसंवेद्य लघु लघु लघुध्वनेः भाष्यस्य च श्रूयमाणस्य मन्त्रस्य ध्येयसम्मुखीकरणाय आवर्तनं जप इत्युक्तम्। ये मानसन्तः संकल्प वैखरी व्यापारात् यदानीं साधकः योगी विरमति तदानीं मनसि अन्तः सञ्जल्परूप उपांशुर्भवति, स्वयं श्रोतुं शक्यते किन्तु अन्येभ्यः श्रोतुं न शक्यते। तादृशः जपः भवति मध्यमायां। तादृशसंज्ञस्य स्वसंवेद्य लघुध्वने भाषस्य स्वसंवेद्य भवति केवलं स्वयमेव श्रोतुं शक्यते, अनेन श्रोतुं न शक्यते, तद्भवति लघुध्वनिः। अस्य ध्वनेः भाष्यस्य च श्रूयमाणस्य यत् उपांशुना उच्चार्यमाणस्य उपांशुना श्रूयमाणस्य सूक्ष्मश्रुति उत्पादनेन सूक्ष्मशब्दस्य श्रवणात्मकं श्रूयमाणस्य मन्त्राणां यत् ध्येयसम्मुखीकरणं यस्य मन्त्रस्य तत् चुम्बकेनाभिमन्त्रिता यस्य तत्र परात्रिशिकादौ परा बीजस्य ध्यानं कुर्वतः यस्य देवताया ध्यानं करोति स मुहूर्तेन साधकस्य पुरतः आविर्भवति। तो एवमेव इहापि मन्त्रस्य ध्येयसम्मुखीकरणाय आवर्तनं जप इत्युक्तम्। पुरा ध्यानं तदनन्तरं इदानीं ध्याने सातत्यं भवति तदानीं समाधिः, समाधेरनन्तरं जपः। तो सम्मुखी करणाय आवर्तनं जपः। ऊहम् इदानीं लक्षयितुम् आह। ऊहो विवीक्षणं वस्तु विकल्पानन्तरोदितः। वस्तु वीक्षणम् अभिवीक्षणं विकल्पानन्तरोदितः। विकल्प तत्र ऊहा भवति यत्तद्धं मतिः पुंसा भ्रमति अन्धैव मार्गति। यत्तद् ऊहं मतिः पुंसां भ्रमति अन्धैव तत् कुर्वन्नुच्यते प्राणः इत्यनेन विद्यापादे प्राणाख्यस्य वायोः सौक्ष्म्याच्च लक्ष्यं नुदन् ऊहन् यदुक्तं यथा च श्रीमद्स्वयंभुवे नुदन् ऊहः प्रवर्तते। तो ऊहा भवति ऊक्षणात्मक ये अभिवीक्षणात्मकम्। अत्र ऊह तर्कणे तर्के वा इत्यस्य केवलम् अभिवीक्षणात्मकं धातु तत्तद् भूमिका प्राप्ति तो लब्धे वस्तुनि असन्तोषकृत कृतात् विकल्पात् समनन्तरम् उद्भूतो ज्ञेयः। ऊहः भवति यदानीं मत्पुंसां मार्गति अर्थात् अन्धेव मार्गति यदानीं मतिः भ्रमति। मतिभ्रमः तत् मतिभ्रमः भवति स्पष्टघटावभास अस्पष्टघटावभासी। यथा अस्पष्टघटावभासे यथा विभ्रमः भवति तत् कुर्वन् तत् प्राणस्य नित्य स्पन्दात्मकत्वात् तस्य संयोगेन बुद्धेः मतिरपि चञ्चला जायते, तेन भ्रमः भवति। अवहित कर्णेन्द्रिय संचारवताम्
आयत्तप्राणवतां बुद्धिः स्थिरा भवति तत् कुर्वन्नुच्यते इत्यनेन विद्यापादे प्राणस्य वायोः सौक्ष्म्यात् लक्ष्यं नुदन् ऊहनम् उक्तम् प्राणः अतिसूक्ष्मः तत्र मति इत्यादि संयोगेन ऊह अर्थात् अभिवीक्षणात्मक अभिवीक्षणे प्रवृत्तः प्रवर्तते यथा च स्वामवे यदन्नूह प्रवर्तते नुदन् ऊह तादृशं भ्रमं नुदन् अपकुर्वन् यत् या बुद्धिवृत्ति या वृत्तिः सा वृत्ति ऊह इति पदेन निर्दिश्यते ऊहो अविवीक्षणात्मक तद्भूमिका प्राप्तितो लब्धे वस्तुनि असंतोषकृत कृतात् विकल्पात् वस्तुनि असंतोषकृतात् विकल्पः भवति विमर्श एव आश्यानतां प्राप्तः विकल्पः अविद्या संसर्गात् अविद्या अज्ञान श्लेषात् तो तेन वस्तुनि असंतोषः भवति तत्र अस्पष्ट घटावभास रूप असंतोषः भवति तस्मात् विकल्पात् समनंतर उदितः उद्भूतः ये उद्भूतः भवति ऊह तो स्पष्ट घटावभासः ऊह अस्पष्ट स्थानीयः ऊह अस्पष्ट घटावभास इत्यस्य मतिविभ्रमस्य यद्वा संतोषकृतात् असंतोषकृतात् विकल्पात् समनन्तरम् उदेति किं भवति स्पष्टं भवति ये पाम तो ये ऊह ये पद ऊह इति तत्र तस्मिन् ऊह असौ कार्ये योगिन उपयोगित्वात् तो ऊह शोभनम् एतावता ऊह इति परिभाषितं किन्तु कस्मिन् कार्यम् ऊह इत्यस्य कश्चित् विषयः भवितव्यः ऊह्यः किम् अत्र भवेत् इति वीप्सायाम् उच्यते अथ कस्मिन् यदा वेत्ति पदं हेयम् उपादेयं च तत्स्थितेः तत्पोषकं विपक्षं च तच्च तत्पोषकं परम् ऊह इति यदानीं हेयम् उपादेयं पदं वेत्ति हेयं किम् उपादेयं किं तत् स्थितेः पोषकं विपक्षं च हेयस्य हेयत्वपोषकम् उपादेयस्य उपादेयत्वपोषकं यद्वर्तते अत्र एषु व्यस्तसमस्तेषु व्यस्त कस्मिंश्चित् हेय वस्तुविशेषे अशेषतः हेये समष्टिहेये यद्वा समष्टि व्यस्ततया उपादेये समष्टितया उपादेये यत् योगिनः यत्नविशेषः भवति विभान्ति शक्तयो विश्वं व्याप्य भानोरिव द्विषः यथा भानोः सूर्यस्य प्रकाशः विभाति तद्वद् योगिनः व्यस्तसमस्तेषु हेयोपादेय इत्यादि ऊहे येषां फलं योगिनः नानाविधा शक्तयः विश्वं व्याप्य विश्वव्यापिन्यः शक्तिरश्मयः विभान्ति तो आदौ ऊहस्य फलं प्रोक्तम् ऊह किम् इति अस्य किञ्चित् विस्तरेण अस्मिन् श्लोके वर्तते तस्य ऊहस्य स्थितिरवस्थानं ततो हेतोः क्रमेण तो ऊह भवति अवस्थिति तर्हि एव बुद्धिः अवसायः आसमन्तात् यस्मिन् अवसीयते स्थीयते तो अवस्थानं स्थितिः भवति अवसायः ततो हेतोः क्रमेण यदेति यस्मादर्थे यस्मात् कारणात् योगी समुपद्यमान यथा अवस्थित सकल वस्तु अवभासतया हेयं पदं तस्य च पोषकं तद्विपक्षं विपक्षपोषकं वा इति तो येन हेतुना तत्र ऊहः कीदृशः भवति यस्मात् कारणात् समुत्पद्यमान यथा अवस्थित सकल वस्तु अवभासते सकल वस्तु इति अग्रे व्यस्ति समस्ति व्यस्ति समष्टि इति पदेन अग्रे यस्य उपब्रह्मणं भविष्यति समुत्पद्यमान यथा अवस्थित सकल वस्तु अवभासतया हेयं पदम् तस्य च पोषकं तद्विपक्षं विपक्षपोषकं च वेत्ति योगी एवं अर्थात ये यथा वेदांतिषु नित्यानित्यवस्तु विवेकः भवति सदसद्वस्तु विवेकः भवति तद्विवेकः योगिनः गुरोः कृपया एव भवति तत्र उच्यते अस्माकं रहस्यागमेषु यत् विवेकवृत्त्यवच्छिन्न चैतन्यात्मिका वृत्तिः भवति गुरुपादुका
तो सा विवेकवृत्त्यवच्छिन्न चैतन्यात्मिका या गुरुपादुका भवति, सा गुरुपादुका द्विप्रकारा। विवेकः भवति, विवेकवृत्तिः अपि हेय उपादे हेय उपादे उपादानात्मिका भवति। विवेकः अपि विचिर पृथक् भावः, हेयम् उपादेयात् पृथक् करणीयम्। तो तत्र हेयं पदं तस्य च पोषकं यद् विपक्षं विपक्षपोषकं वा इति। हेय पदस्य विपक्षकं पोषकं और विपक्षस्य तद्विपक्षकं विपक्षपोषक तत्र उपादेय इति। तत् तथा उपादेयं तत्पोषकं विपक्षकं विपक्षपोषकं जानाति। तत्र ये तद्भवति जपात् ऊर्ध्वम् और समाधेरपि। ये जपः अत्र सविकल्प सबीज संप्रज्ञात इत्यादि समाधीनाम् अवान्तरभेदाः मृगेन्द्रतन्त्रे न स्वीक्रियन्ते। तो तत् स्थाने ऊह इति सवितर्क निर्वितर्क समाधि भेदानाम् अवान्तरभेदेषु केवलं मत्तु ऊह मात्रं योगिनः यत् ऊह ऊह्यते ऊह नाम स्थितिरवस्थानम् इत्यस्य अत्र निरूपणं वर्तते। अत एष प्रकृष्टं योगाङ्गम्। और कदाचित् शंका स्यात् चेत् अप्रसिद्धत्वात् योगाङ्गत्वेन तन्त्रालोके तु षडङ्ग योग इत्येव स्वीकृतम्। तत्र यमनियमादीनां योगस्य अंगांगत्वेन न स्वीकृतम्। अत्र ऊहतर्क यमनियमादीनि व्यावृत्य अपि षड् षड् षडङ्गानां षडङ्गेषु ऊह और जप ऊह इत्यनयोः समावेशे कृते सति षडङ्गानि जायन्ते, षडङ्गानि भवन्ति। तदोक्तं मालिनी विजये। तो प्रकृष्टं योगांगं तत्र क्वापि तत्र अस्य उपोद्बलकत्वेन मालिनी विजयस्य मालिनी विजयस्य उदाहरणं दीयते। योगांगत्वे समानेपि तर्को योगांगमुत्तमम् हे आद्यो आलोचनाय इत्यादि। तत्र योगांगत्वे समानेपि तर्को योगांगमुत्तमम्। तो यद्यपि यमनियमानोत्तर संज्ञा नास्ति, आसनस्यापि नास्ति, प्राणायाम प्रत्याहार धारणा ध्यान समाधि एतेषां समाधि तत्र आसनम् अपि आसनस्यापि क्वचित् उल्लेखः वर्तते। तो ऊहस्य सर्वोपरित्वं मालिनी विजयतन्त्रे स्थापितम्। स्वायंभवतन्त्रेऽपि अनेन लक्षयेद् योगी योगसिद्धिप्रवर्तकम्। यह योगी ऊहे अर्थात तर्के समर्थः भवति। ऊहे तर्को योगांगम उत्तमम् अर्थात मालिनी विजय ऊह इत्यस्य पर्यायत्वेन तर्क एव सूच्यते सूचितम्। ऊह तर्के इति धात्वर्थात् स्वयंभुवेपि अनेन लक्ष्येद् योगी योगसिद्धिप्रवर्तकं निरोधकं च यद् वस्तु बहुधा संव्यवस्थितम् इति। अनेन स्वयंभुवतन्त्रे अनेन योगसिद्धिप्रवर्त अग्रे वक्ष्यति विभान्ति शक्तियो विश्वं व्याप्य भानोरिव त्रिषः इत्यादि रीत्या अग्रे अस्मिन् अवस्थितस्य योगिनः योगसिद्धेः लाभः यद्भवति तत्र स्वयंभुवेपि एवं प्रोक्तम्। इत्थं योगाङ्गानि युक्त्वा फलमेषाम् अविधातुम् आह। योगाङ्गानि अष्टौ अङ्गानि प्रतिपाद्य येषां फलं किम् एषु व्यस्तसमस्तेषु कृतयतनस्य योगिनः एषु व्यष्टि। तत्र एकैकम् अङ्गे ऊहे वा जपे वा समाधौ वा ध्याने वा प्रत्याहारे वा एकैकस्मिन्नपि यः योगी यत्नं करोति व्यस्ते समस्तेषु योगाङ्गेषु तस्य विश्वं व्याप्य भानोरिव त्विषः रश्मयः योगिनः शक्तयः विभान्ति। अत्र फलाध्याये योगिनाम् अस्मिन् एवं धारणा ध्यान इत्यादीनां संयमः इति नाम भवति। तत्र संयमे कृते सति वामे नेत्रे नाभौ संयमेन कायव्यूह ज्ञानं भवति। और तत्र मूर्धा ज्योतिः संयमात् सिद्धदर्शनं भवति। एवं फलानि योगस्य फलानि तत्तत्स्थानेषु धारणा ध्यान समाधि इत्यादीनाम् एकैकस्य आहत्य वा यत् फलं प्रोक्तं तद्वदिहापि समस्तेषु सर्वेषाम् अङ्गानाम् अर्थात् ऊहपर्यन्तानाम् अनुष्ठिते सति और ऊहपर्यन्तेषु अनुस्थितस्य योगिनः यद्वा एकैकस् केवले
प्रत्याहारमात्रे प्राणायामे एव धारणायामे एव ध्याने वा समाधौ वा एकैकस्मिन् अंगे अपि स्थितस्य कृतयत्नस्य योगिनः विश्वं शक्तयः विभान्ति भानो रिवत्विषः। तत्र ग्रामदग्धे किं वर्तते एकः रामचन्द्र शर्मा वा ग्रामे देश दग्धे ग्रामदग्धः इति नयेन योगस् योगस्य एकस्मिन्नपि अंगे निष्ठितस्य संपूर्णस्य योगस्य फलं प्राप्यते इति उपपादितमाचार्य एवं सर्वस्य समष्टि रूपेण तत्र सत्वात् एकांगे स्थिते सति सर्वेषु अंगेषु अव्याहत गति स्वाभाविकी। आचार्य नारायण न तमीष्टे नरः कश्चित् रक्षो दानव मानवाः रोरुचानमतीत्येतान् दृक्क्रिया प्राणरोचिता। उन्नतमीष्टे नरः तम नाम अत्र न तमीष्टे रक्षो रोरुचानम अतीत्य एतान् दृक्क्रिया प्राणरोचिषा कोपि नरः एषु प्राणायामादि अंगेषु समस्तेषु असमस्तेषु वा कृताभ्यासस्य योगिनः सर्वाः शक्तयो विवस्वत इव दीप्तयो विश्वं व्याप्य भान्ति भ्राजन्ते। सर्वकार्येषु अयम् अव्याहत सामर्थ्यः स्यादित्यर्थः। तथा ही नैनम अत्युग्र तेजस्त्वात् देदीप्यमानं संतं राक्षस दानव त्रिदश मनुजेभ्यः कश्चिदपि आक्रामति। एवं योगिनः तत्र त्रिदशेषु देवता अपि अस्य ये तत्र गीतायां एकः श्लोकः वर्तते तस्य रक्षोघ्नम् एतत् मन्त्रः स्थाने ऋषिकेश तव प्रकीर्त्या जगत् प्रहृष्यते अनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति सिद्ध संघाः। तो ये सिद्ध संघाः भवन्ति सिद्ध योगिनः ये प्राणायामादि अंगेषु समस्तेषु कृताभ्यासाः योगिनः तेषां संघः सिद्ध संघः। सर्वे नमस्यन्ति च सिद्ध संघाः। तो सर्वे भी सिद्ध संघाः तत्र नम इति अत्र आवेश प्रवेश इत्यर्थे अपि नम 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 नमस्क्रियाया अर्थः आगमिकाः कुर्वन्ति। तो अन्ये सर्वेपि नैनं मनुजेभ्यः कश्चिदपि आक्रामते। न केवलं न आक्रामते किन्तु एतान् वीक्ष्य भिया ते पलायन्ते। स्थाने ऋषिकेश तव प्रकीर्त्या जगत प्रेरिष्यति अनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसंघाः। प्रकृष्टैर्तर्येव तत्र योगिनः अपि ये भगवतः योगैश्वर्यं पश्य मे योगम ऐश्वरम ऐश्वर्यम ऐश्वरम योगः योगीषु अपि योगीषु अपि योगीन् अपि व्याप्नोति योगिनम् अपि व्याप्नोति। तेन सर्वेपि राक्षस दानव त्रिदश मनुष्या इत्यादयः तं दर्शयितुं न शक्नुवन्ति। प्रकृष्टैर्ज्ञानक्रियावीर्यतेजोभिरेतान् दानवादीन् अतीत्य अतिक्रम्य स्थितत्वात्। तो ज्ञानेन ज्ञानक्रिया वीर्यतेजो भी एभ्यः दानवादिभ्यः स तु अतीव उत्कृष्टः जायते। अतएव ये यतो हि अवराः उत्कृष्टं दर्शयितुं न शक्नुवन्ति तद्वत् ईदृशं योगिनम् अपि ये राक्षस त्रिदशाः दानवादयः एनं प्रभवितुं न शक्नुवन्ति। अस्य रोरुचानम् इति विशेषणद्वारेण हेतु रोरुचानं प्राणरोचिषा रोरुचानं तत्र विभान्ति भानोरिवत्विषः यद् सूर्यवत् यथा सूर्यः स्वरश्मिभिः रोरुचानं यद् भवति तद्वत् रुचिवान् भवति। एवं रोरुचानम् इति विशेषणद्वारेण हेतुः। अत्र मुनिः प्रश्नयति निवृत्तेर्मनसो हेतुः संसर्गात् प्राणखेदनं निवृत्तिर्धारणादीनं मूलं सर्वस्य तत्ततः विस्तरेण सुरश्रेष्ठ विकृष्टं च यत्सदं अन्यद साधनं किंचित योग सिद्धैश्च कथ्यताम्। तो अत्र
ये प्राणखेद अतीव मनसः निवृत्तिहेतु प्राणायामः स च अतीव भवति। प्राणखेदनम् उपरि प्रोक्तं, प्राणस्य खेदनं निपीडनं वशीकरणं निवृत्तिधारणादीनां मूलं सर्वस्य तत्ततः। एतेषां मूलं किम् और तत्सर्वं हे सुरश्रेष्ठ विस्तरेण विप्रकृष्टं चेदास्थितं। ये मुनिः यदा कदाचित् तस्य प्रथमः भागः अस्माभिरधीतं, तत्र मुनिः भरद्वाजः इन्द्रं पृच्छति। अस्य प्रथमे भागे तत्र मुनिः सर्वेपि कलापग्रामे नारायणाश्रमे मुनयः लिङ्गार्चनं कुर्वाणाः स्थिताः। तान् वीक्ष्य इन्द्रः तत्र आगच्छति। इन्द्रः तत्र आगच्छति यत् भवान् चोदनलक्ष्मणतो धर्मः यज्ञादिरेव धर्मः इत्यादि मीमांसावाक्यम् उपेक्ष्य शिवलिङ्गार्चनं कथं कुरुतः इति इन्द्रेण उपालम्भः। तन्त्रं तत्र भगवतः आविर्भावः भवति और तेन भगवतः परमेश्वरेण सम्पूर्णं ये मृगेन्द्रतन्त्र कामिकागम इति नामधेयः। अस्य मूलं तु कामिकागमः वर्तते। तदिदानीं लुप्तप्रायः। तस्य संक्षिप्तं संस्करणं मृगेन्द्रतन्त्रम् इति नामधेयः अस्माभिः अधीयते। विस्तरेण सुरश्रेष्ठ विप्रकृष्टं यथा स्थितं यदन्यत् साधनं किञ्चित् योगसिद्धेश्च कथ्यताम्। तत्र अस्य महत् यद् आगमिकाः भवन्ति सुखोपायः तत्र लिखति कः क्षेमेन्द्रः प्राणायामादि यन्त्रणात्रूटनम् आसनप्राणायामादि यन्त्रणात्रूटं महत्कष्टं वेकस्मिन्नेव आसने दीर्घं यावत् अवस्थितिः और प्राणस्य निग्रहः अपि ततोपि महत् कष्टं। यदि अन्यत् कश्चित् साधनं सरलतरं तत्र अनुष्ठाने सुकरं साधनं स्यात् चेत् तदस्माकं कृते कथ्यताम्। इतः परं श्वः ध्येष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थाववात्। नारायण।